इंद्रियार्थान् विमूढात्मा विद्यासारः स उच्यते इंद्रियाणि मनसा यं यागयः कर्मेन्द्रियेण कर्मयोगामसक्तः स विशिष्यते एतं कुरु कर्म त्वं कर्मयोगकर्मणः शरीरयात्रा विजतेन प्रसिद्धेन कर्मणः यज्ञात् कर्मणो निरता लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गसमाचरः सः यज्ञः प्रजा सृष्ट्या पुरोवाच प्रजापतिः अनेन प्रसविष्यत्वा वेषनो शिष्टकामधो देवान् भावयतानेनाति देवा भावयन्तु वः परस्यन्ते सर्वकिल्बिषयः पुण्यते ते त्वगं पापाय पञ्चजन्मकारणः अन्नाद्भवन्ति भूतानि पर्जन्यादसमभवः यज्ञात् पर्जन्यो यज्ञकर्मसमुद्भवः कर्म ब्रह्मोद्भवं वेदे ब्रह्माक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तयति हरिः अगोइन्द्रियरामो मोहं पार्थ सजीवति यस्मात् मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नाभूतेनेह कश्चन न चास्य सर्वभूतेषु कचिदग्रभाश्रयः तस्मादसक्तसततं कार्यं कर्म समाचर असक्तो चरन् कर्म परमाप्नोति पूरुषः कर्मण्यैव संसिद्धिमास्थिता जनकादयः लोकसङ्ग्रामेवापि सम्पश्यन् कर्तुमर्हसि यज्ञकाले श्रेष्ठा सप्तदेवैतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे कालस्य कर्तव्यं त्रिषु लोकेषु किञ्चन मानवात्मवार्तव्यं वर्त एव च कर्मणि यदि मम न वर्तेयं जातु कर्मण्यतद्विदः मम वर्त्मानो वर्तन्ते मनुष्याः पार्थ सर्वशः पूजे देवी मे लोकान् पूर्यं कर्म चेदहं सङ्करस्य च कर्तस्य मोहन्यामि मामडाः कर्मण्यविद्वांसो यदा कुर्वन्ति भारत कुर्यात् विद्वान् सदा सर्वराशिकेशलोकसङ्ग्रहं बुद्धिवेदं जनयो धर्म्यानं कर्मसंज्ञिनं दोषये सर्वकर्माणि विद्यायुक्तसमाचरन् प्रकृतेः क्रियमाणानि गुणैककर्माणि सर्वशः अहङ्कारविमूढात्मा कर्ताहमिति मन्यते अतोऽविद्तो महाबाहो गुणकर्मविभागयोः गुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृते गुणसम्मूढः सज्जते गुणकर्मसु तान्युक्तविदो मन्दान् कृष्णविन्न विचारयेत् मयि सर्वाणि कर्माणि सञ्जस्य धर्महेतसः निरासे निर्ममो भूत्वा युध्यस्व जगदज्वरः एवमेव नित्यमानुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्ते देवि कर्मभिः सूयन्तो नानुतिष्ठन्ति मे हतं सर्वज्ञानविमूढांस्तानि त्रिनष्टान चेतसः प्रकृतिं यान्ति भूतानि निग्रहं किं करिष्यति इन्द्रियासेन्द्रियास्ते रागदेशो व्यवस्थितौ तयोर्नव समागच्छेतौ अस्य परिपन्थिनौ